त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्म पापसंहारम् एकबिल्वं शिवार्पणं त्रिशाकै बिल्वपत्रैश्च हश्चित्रै कोमलै शुभै शिवपूजां करिष्यामि एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे शुद्धन्ति सर्वपापेभ्यः एकबिल्वं शिवार्पणं सालग्रामशिलामेकं जातुमिष्टाय यच्चयेत् सोमयज्ञमहापुण्यम् एकबिल्वं शिवार्पणं दन्तिकोटिसहस्राणि वाजपेयरथानि च कोटिकन्या महादानम् एकबिल्वं शिवार्पणं पार्वत्या स्वेदतोत्पन्नं महादेवस्य च प्रियं बिल्ववृक्षं नमस्यामि एकबिल्वं शिवार्पणं दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणं मूलतो ब्रह्मरूपाय अद्यतो विष्णुरूपिणे अग्रते शिवरूपाय एकबिल्वं शिवार्पणं बिल्वाष्टकम् इदं पुण्यं यत्पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्ता शिवलोकमवाप्नुयात् ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवमुनिप्रवरार्चितलिङ्गं कामदहनकरुणाकरलिङ्गं रावणदर्पविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं सर्वसुगन्धसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं दक्षसुयज्ञविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गं सञ्चितपापविनाशकलिङ्गं तत्प्रणमामि सदा देवगणार्चितसेवितलिङ्गं भावैर्भक्तिभिरेव च लिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गं सर्वसमुद्भवकारणलिङ्गम् अष्टदरिद्रविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं गुरुगुरुसुरवरपूजितलिङ्गं सुरवनपुष्पसदाचितलिङ्गं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं लिङ्गाष्टकम् इदं पुण्यं यत्पठेत् शिवसन्निधौ शिवलोकमवाप्नुयात् शिवेन सह मोदते। ॐ नमः शिवाय, ॐ महेश्वराय, ॐ शम्भवे नमः, ॐ पिनाकिने नमः, ॐ शशिशेखराय नमः, ॐ वामदेवाय नमः, ॐ